श्रीमच्छंकर भगवत्पाद विरचितम् श्रीमद्भगवद्गीता भाष्यम् अथ त्रयोदशोऽध्यायः। सप्तमे अध्याये सूचिते द्वे प्रकृती ईश्वरस्य त्रिगुणात्मिका अष्टधा भिन्ना अपरा संसारहेतुत्वात्। परा च अन्या जीवभूता क्षेत्रज्ञलक्षणा ईश्वरात्मिका याभ्यां प्रकृतिभ्याम् ईश्वरः जगद् उत्पत्तिस्थितिलयहेतुत्वं प्रतिपद्यते। तत्र क्षेत्र क्षेत्रज्ञलक्षण प्रकृतिद्वयनिरूपणद्वारेण तद्वतः ईश्वरस्य तत्त्वनिर्धारणार्थं क्षेत्राध्यायः आरभ्यते। अतीतानन्तराध्याये च अद्वेष्टा सर्वभूतानाम् इत्यादिना यावत् अध्यायपरिसमाप्तिः तावत् तत्त्वज्ञानिनां सन्न्यासिनां निष्ठा यथा ते वर्तन्ते इत्येतत् उक्तम्। केन पुनः ते तत्त्वज्ञानेन युक्ताः यथोक्तधर्माचरणात् भगवतः प्रिया भवन्ति इति एव तर्थश्च अयम् अध्यायः आरभ्यते। प्रकृतिश्च त्रिगुणात्मिका सर्वकार्यकरणविषयाकारेण परिणता पुरुषस्य भोगापवर्गार्थकर्तव्यतया देहेन्द्रियाद्याकारेण संवत्न्यते। सोऽयं संघातः इदं शरीरम्। तदेतत् भगवान् उवाच। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। इदम् इति सर्वनाम्ना उक्तं विशिनष्टि शरीरम् इति। हे कौन्तेय, क्षतत्राणात् क्षयात् क्षरणात् क्षेत्रवद्वा अस्मिन् कर्मफलनिष्पत्तेः क्षेत्रम् इति। इति शब्दः एवं शब्दपदार्थकः क्षेत्रम् इत्येवम् अभिधीयते कथ्यते। एतत् शरीरं क्षेत्रं यः वेत्ति विजानाति आपादतलमस्तकं ज्ञानेन विषयीकरोति। स्वाभाविकेन औपदेशिकेन वा वेदनेन विषयीकरोति विभागशः। तं वेदितारं प्राहुः कथयन्ति क्षेत्रज्ञः इति। इति शब्दः एवं शब्दपदार्थकः एव पूर्ववत् क्षेत्रज्ञः इत्येवम् आहुः। के तद्विदः तौ क्षेत्रक्षेत्रज्ञौ ये विदन्ति ते तद्विदः। एवं क्षेत्रक्षेत्रज्ञौ उक्तौ। किम् एतावन्मात्रेण ज्ञानेन ज्ञातव्यौ इति न इति उच्यते। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्यज्ञानं मतं मम। क्षेत्रज्ञं यथोक्तलक्षणं चापि मां परमेश्वरम् असंसारिणं विद्धि जानीहि। सर्वक्षेत्रेषु यः क्षेत्रज्ञः ब्रह्मादिस्तम्भपर्यन्ता अनेकक्षेत्रोपाधिप्रविभक्तः तं निरस्त सर्वोपाधिभेदं सद् असद् आदिशब्दप्रत्ययागोचरं विद्धि इति अभिप्रायः। हे भारत, यस्मात् क्षेत्र क्षेत्रज्ञ ईश्वरयाथात्म्य व्यतिरेकेण न ज्ञानगोचरम् अन्यत् अवशिष्टम् अस्ति, तस्मात् क्षेत्र क्षेत्रज्ञयोः ज्ञेयभूतयोः यत् ज्ञानं क्षेत्रक्षेत्रज्ञौ येन ज्ञानेन विषयीक्रियेते तत् ज्ञानं सम्यग्ज्ञानम् इति मतम् अभिप्रायः मम ईश्वरस्य विष्णोः।
ननु सर्वक्षेत्रेषु एक एव ईश्वरः न अन्यः तद्व्यतिरिक्तः भोक्ता विद्यते चेत् ततः ईश्वरस्य संसारित्वं प्राप्तम्। ईश्वर व्यतिरेकेन वा संसारिणः अन्यस्य अभावात् संसार अभाव प्रसंगः। तच्च उभयम् अनिष्टम्। बंध मोक्ष तद्धेतु शास्त्रानर्थक्य प्रसंगात् प्रत्यक्षादि प्रमाण विरोधाच्च। प्रत्यक्षेण तावत् सुख दुःख तद्धेतु लक्षणः संसारः उपलभ्यते। जगद्वैचित्र्य उपलब्धेश्च धर्म अधर्म निमित्तः संसारः अनुमीयते। सर्वम् एतत् अनुपपन्नम् आत्मा ऐश्वर्य एकत्वे। न ज्ञान अज्ञानयोः अन्यत्वेन उपपत्तेः। दूरमेते विपरीते विषूचि अविद्याया च विद्येति ज्ञाता। तथा तयोः विद्याविषययोः फलभेदः अपि विरुद्धः निर्दिष्टः। श्रेयश्च प्रेयश्च इति। विद्याविषयः श्रेयः, प्रेयस्तु अविद्याकार्यम् इति। तथा च व्यासः द्वाविमौ अथ पन्थानौ इत्यादि, इमौ द्वावेव पन्थानौ इत्यादि च। इह च द्वे निष्ठे उक्ते। अविद्या च सहकार्येण हातव्या इति श्रुतिस्मृतिन्यायेभ्यः अवगम्यते। श्रुतयः तावत् इह चेत् अवेदीदथ सत्यमस्ति, न चेद् इह अवेदीन् महती विनष्टिः। तमेवं विद्वान् अमृत इव भवति, नान्यः पन्था विद्यते अयनाय। विद्वान् न बिभेति कुतश्चन। अविदुषः तु अथ तस्य भयं भवति। अविद्यायाम् अंतरे वर्तमानाः ब्रह्म वेद ब्रह्मैव भवति। अन्यः असौ अन्योऽहम् अस्मि इति न स वेद। यथा पशुः एवं स देवानाम्। आत्मवित् यः स इदं सर्वं भवति। यदा चर्मवत् इत्याद्याः सहस्रशः। स्मृतयश्च अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः। समं पश्यन् हि सर्वत्र इत्याद्याः। न्यायतः च सर्पान् कुशाग्राणि तथोदपानं ज्ञात्वा मनुष्याः परिवर्जयन्ति। अज्ञानतः तत्र पतन्ति। केचिज्ज्ञाने फलं पश्य यथा विशिष्टम्। तथा च देहादिषु आत्मबुद्धिः अविद्वान् रागद्वेषादिप्रयुक्तः धर्माधर्मानुष्ठानकृत् जायते म्रियते च इति अवगम्यते। देहादिव्यतिरिक्तात्मदर्शिनः रागद्वेषादि प्रहाणापेक्ष धर्माधर्म प्रवृत्ति उपशमात् मुच्यन्ते इति न केनचित् प्रत्याख्यातुं शक्यं न्यायतः। तत्र एवं सति क्षेत्रज्ञस्य ईश्वरस्य एव सतः अविद्याकृत उपाधिभेदतः संसारित्वम् इव भवति। यथा देहादि आत्मत्वम् आत्मनः। सर्वजन्तूनां हि प्रसिद्धः देहादिषु अनात्मसु आत्मभावः निश्चितः अविद्याकृतः। यथा स्थाणौ पुरुषनिश्चयः। न च एतावता पुरुषधर्मः स्थाणोः भवति। स्थाणुधर्मो वा पुरुषस्य, तथा न चैतन्यधर्मो देहस्य। देहधर्मो वा चेतनस्य सुखदुःख मोहात्मकत्वादि हि आत्मनः न युक्तः।
अविद्याकृतत्वाविशेषात् जरामृत्युवत्। न अतुल्यत्वात् इति चेत् स्थाणुपुरुषौ ज्ञेयावेव सन्तौ ज्ञात्रा अन्योन्यस्मिन् अध्यस्तौ अविद्यया। देहात्मनोः तु ज्ञेयज्ञात्रोः एव इतरेतर अध्यासः इति न समः दृष्टान्तः। अतः देहधर्मः ज्ञेयः अपि ज्ञातुः आत्मनः भवति इति चेत् न अचैतन्यादिप्रसङ्गात्। यदि हि ज्ञेयस्य देहादेः क्षेत्रस्य धर्माः सुखदुःखमोहेच्छादयः ज्ञातुः भवन्ति तर्हि ज्ञेयस्य क्षेत्रस्य धर्माः केचित् आत्मनः भवन्ति अविद्याध्यारोपिताः। जरामरणादयस्तु न भवन्ति इति विशेषहेतुः वक्तव्यः। न भवन्ति इति अस्ति अनुमानम्। अविद्याध्यारोपितत्वात् जरामरणादिवत् इति हेयत्वात् उपादेयत्वाच्च इत्यादि। तत्र एवं सति कर्तृत्व-भोक्तृत्वलक्षणः संसारः ज्ञेयस्थः ज्ञातरि अविद्यया अध्यारोपितः इति न तेन ज्ञातुः किञ्चित् दुष्यति यथा बालैः अध्यारोपितेन आकाशस्य तलमलिनत्वादिना। एवञ्च सति सर्वक्षेत्रेषु अपि सतः भगवतः क्षेत्रज्ञस्य ईश्वरस्य संसारित्वगन्धमात्रम् अपि नाशङ्क्यम्। न हि क्वचिदपि लोके अविद्याध्यस्तेन धर्मेण कस्यचित् उपकारः अपकारो वा दृष्टः। यत्तु उक्तं न समः दृष्टान्तः इति तत् असत्। कथम्? अविद्याध्यासमात्रं हि दृष्टान्तदार्ष्ट्रान्तिकयोः साधर्म्यं विवक्षितम्। तत् न व्यभिचरति। यत्तु ज्ञातरि व्यभिचरति इति मन्यसे तस्य अपि अनैकान्तिकत्वं दर्शितं जरादिभिः। अविद्यावत्वात् क्षेत्रज्ञस्य संसारित्वम् इति चेत् न। अविद्यायाः तामसत्वात्। तामसो हि प्रत्ययः आवरण आत्मकत्वात् अविद्या विपरीतग्राहकः संशय उपस्थापको वा अग्रहणात्मको वा विवेक प्रकाश भावे तत् अभावात् तामसे च आवरणात्मके तिमिरादिदोषे सति अग्रहणादेः अविद्यात्रयस्य उपलब्धेः। अत्र आह एवं तर्हि ज्ञातृधर्मः अविद्या न करणे चक्षुषी तैमिरिकत्वादिदोषोपलब्धेः। यत्तु मन्यसे ज्ञातृधर्मः अविद्या तदेव च अविद्याधर्मवत्वं क्षेत्रज्ञस्य संसारित्वम्। तत्र यदुक्तम् ईश्वर एव क्षेत्रज्ञः न संसारी इत्येतत् अयुक्तम् इति तत् न। यथा करणे चक्षुषी विपरीतग्राहकादिदोषस्य दर्शनात्। न विपरीतादिग्रहणं तन्निमित्तं वा तैमिरिकत्वादिदोषः गृहीतुः। चक्षुषः संस्कारेण तिमिरे अपनीते गृहीतुः अदर्शनात् न गृहीतुर्धर्मः यथा। तथा सर्वत्र एव अग्रहण विपरीत संशय प्रत्ययास्तन्निमित्ताः करणस्य एव कस्यचित् भवितुम् अर्हन्ति न ज्ञातुः क्षेत्रज्ञस्य। संवेद्यत्वाच्च तेषां प्रदीप प्रकाशवत् न ज्ञातृधर्मत्वम्। संवेद्यत्वाद् एव स्वात्म व्यतिरिक्त संवेद्यत्वम्। सर्वकरणवियोगे च कैवल्ये सर्ववादिभिः अविद्यादिदोषवत्वान् अभ्युपगमात्। आत्मनः यदि क्षेत्रज्ञस्य अग्नि उष्णवत् स्वः धर्मः ततः न कदाचित् अपि तेन वियोगः स्यात्।
अविक्रियस्य च व्योमवत् सर्वगतस्य अमूर्तस्य आत्मनः केनचित् संयोग वियोग अनुपपत्तेः सिद्धं क्षेत्रज्ञस्य नित्यमेव ईश्वरत्वम् अनादित्वान् निर्गुणत्वात् इत्यादि ईश्वरवचनाच्च। ननु एवं सति संसार संसारित्वाभावे शास्त्रानर्थक्यदाख्यादिदोषः स्यात् इति चेत् न। सर्वैः अभि उपगतत्वात् सर्वैः हि आत्मवादिभिः अभ्युपगतः दोषः न एकेन परिहर्तव्यः भवति। कथम् अभ्युपगतः इति मुक्तात्मनां हि संसार संसारित्व व्यवहाराभावः सर्वैः एव आत्मवादिभिः इष्यते, न च तेषां शास्त्रान् अर्थक्यादि दोषप्राप्तिः अभ्युपगता। तथा नः क्षेत्रज्ञानाम् ईश्वरैकत्वे सति शास्त्रानर्थक्यं भवतु। अविद्याविषये च अर्थवत्वम् यथा द्वैतिनां सर्वेषां बन्धावस्थायाम् एव शास्त्रादि अर्थवत्वं न मुक्तावस्थायाम् एवम्। ननु आत्मनः बन्धमुक्तावस्थे परमार्थत एव वस्तुभूते द्वैतिनां सर्वेषाम्। अतः हेयोपादेय तत्साधनसद्भावे शास्त्रादि अर्थवत्वं स्यात्। अद्वैतनां पुनः द्वैतस्य अपरमार्थत्वात् अविद्याकृतत्वात् बन्धावस्थायाश्च आत्मनः अपरमार्थत्वे निर्विषयत्वात् शास्त्राद्यानर्थक्यम् इति चेत् न। आत्मनः अवस्थाभेद अनुपपत्तेः। यदि तावत् आत्मनः बन्धमुक्तावस्थे युगपत् स्यातां क्रमेण वा। युगपत् तावत् विरोधात् न संभवतः स्थितिगति इव एकस्मिन्। क्रमभावित्वे च निर्निमित्तत्वे अनिर्मोक्ष प्रसंगः। अन्यनिमित्तत्वे च स्वतः अभावात् अपरमार्थत्व प्रसंगः। तथा च सति अभ्युपगमहानिः। किंच बन्धमुक्तावस्थयोः पौर्वापर्य निरूपणायां बन्धावस्था पूर्वं प्रकल्प्य अनादिमती अंतवती च तच्च प्रमाणविरुद्धम्। तथा मोक्षावस्था आदिमती अनंता च प्रमाणविरुद्धैव अभ्युपगम्यते। न च अवस्थावतः अवस्थान्तरं गच्छतः नित्यत्वम् उपपादयितुं शक्यम्। अथ अनित्यत्वदोषपरिहाराय बन्धमुक्तावस्थाभेदो न कल्प्यते। अतः द्वैतिनाम् अपि शास्त्रानर्थक्यादिदोषः अपरिहार्य एव इति समानत्वात् न अद्वैतवादिना परिहर्तव्यः दोषः। न च शास्त्रानर्थक्यम् यथा प्रसिद्ध अविद्वत्पुरुषविषयत्वात् शास्त्रस्य। अविदुषां हि फलहेत्वोः अनात्मनोः आत्मदर्शनं न विदुषाम्। विदुषां हि फलहेतुभ्याम् आत्मनः अन्यत्वदर्शने सति तयोः अहमिति आत्मदर्शन अनुपपत्तेः। न हि अत्यन्तमूढः उन्मत्तादिरपि जलाग्न्योः छायाप्रकाशयोः वा ऐकात्म्यं पश्यति। किम् उत विवेकी। तस्मात् न विधिप्रतिषेधशास्त्रं तावत् फलहेतुभ्याम् आत्मनः अन्यत्वदर्शनः भवति। न हि देवदत्त त्वम् इदं कुरु इति कस्मिंश्चित् कर्मणि नियुक्ते विष्णुमित्रः अहं नियुक्तः इति तत्रस्थः नियोगं शृण्वन्नपि प्रतिपद्यते। वियोग विषय विवेकाग्रहणात् तु उपपद्यते प्रतिपत्तिः। तथा फलहेत्वोः अपि। ननु प्राकृतसम्बन्धापेक्षया युक्त्यैव
प्रतिपत्तिः शास्त्रार्थविषया फलहेतुभ्याम् अन्यात्मविषयदर्शने अपि सति इष्टफलहेतौ प्रवर्तितः अस्मि, अनिष्टफलहेतोश्च निवर्तितः अस्मि इति। यथा पितृपुत्रादीनाम् इतरेतर आत्मनि आत्मान्यत्वदर्शने सत्यपि अन्योन्य नियोग प्रतिषेधार्थ प्रतिपत्तिः न व्यतिरिक्तात्म दर्शन प्रतिपत्तेः प्राग एव फलहेत्वोः आत्माभिमानस्य सिद्धत्वात् प्रतिपन्न नियोग प्रतिषेधार्थो हि फलहेतुभ्याम् आत्मनः अन्यत्वं प्रतिपद्यते न पूर्वम्। तस्मात् विधि प्रतिषेधशास्त्रम् अविद्वद्विषयम् इति सिद्धम्। ननु स्वर्गकामो यजेत न कलञ्जं भक्षयेत् इत्यादौ आत्मव्यतिरेकदर्शनाम् अप्रवृत्तौ केवल देहादि आत्मदृष्टीनां च। अतः कर्तुः अभावात् शास्त्रानर्थक्यम् इति चेत् न। यथा प्रसिद्धत एव प्रवृत्ति निवृत्ति उपपत्तेः ईश्वर क्षेत्रज्ञैकत्वदर्शी ब्रह्मवित् तावत् न प्रवर्तते, तथा नैरात्म्यवाद्यपि नास्ति परलोकः इति न प्रवर्तते। यथा प्रसिद्धितस्तु विधि प्रतिषेध शास्त्र श्रवणान्यथानुपपत्त्या अनुपितात्मास्तित्वः आत्मविशेषानभिज्ञः कर्मफल संजात तृष्णः श्रद्धानतया च प्रवर्तते इति सर्वेषां नः प्रत्यक्षम्। अतः न शास्त्रानर्थक्यम्। विवेकिनाम् अप्रवृत्ति दर्शनात् तद् अनुगामिनाम् अप्रवृत्तौ शास्त्रानर्थक्यम् इति चेत् न। कस्यचिदेव विवेक उपपत्तेः अनेकेषु हि प्राणिषु कश्चिदेव विवेकी स्यात् यथेदानीम्। न च विवेकिनम् अनुवर्तन्ते मूढाः रागादि दोषतन्त्रत्वात् प्रवृत्तेः अभिचरणादौ च प्रवृत्तिदर्शनात् स्वाभाव्याच्च प्रवृत्तेः स्वभावस्तु प्रवर्तते इति उक्तम्। तस्मात् अविद्यामात्रं संसारः यथा दृष्टविषयः एव। न क्षेत्रज्ञस्य केवलस्य अविद्या तत्कार्यञ्च। न च मिथ्याज्ञानं परमार्थवस्तु दूषयितुं समर्थम्। न हि ऊषरदेशं स्नेहेन पङ्कीकर्तुं शक्नोति मरीच्युदकम्। तथा अविद्या क्षेत्रज्ञस्य न किञ्चित् कर्तुं शक्नोति। अतः चेत् इदम् उक्तम्। क्षेत्रज्ञं च अपि मां विद्धि अज्ञानेन आवृतं ज्ञानम् इति च। अथ किमिदं संसारिणाम् इव अहम् एवं मम एव इदम् इति पण्डितानामपि शृणु। इदं तत् पाण्डित्यं यत् क्षेत्रे एव आत्मदर्शनम्। यदि पुनः क्षेत्रज्ञम् अविक्रियं पश्येयुः ततः न भोगं कर्म वा आकाङ्क्षेयुः मम स्यात् इति। विक्रियैव भोगकर्मणि। अथ एवं सति फलार्थित्वात् अविद्वान् प्रवर्तते। विदुषः पुनः अविक्रियात्मदर्शिनः फलार्थित्वाभावात् प्रवृत्ति अनुपपत्तौ कार्यकरणसङ्घातव्यापारोपरमे निवृत्तिः उपचर्यते। इदञ्च अन्यत् पाण्डित्यं केषाञ्चित् अस्तु। क्षेत्रज्ञः ईश्वर एव। क्षेत्रञ्च अन्यत् क्षेत्रज्ञस्य एव विषयः। अहं तु संसारी सुखी दुःखी च। संसार उपरमश्च मम कर्तव्यः क्षेत्रज्ञविज्ञानेन ध्यानेन च ईश्वरं क्षेत्रज्ञं साक्षात्कृत्वा तत्स्वरूपौ अवस्थानेन इति। यश्च एवं बुध्यते यश्च बोधयति
नासौ क्षेत्रज्ञः इति। एवं मन्वानः यः सः पंडितापशदः संसारमोक्षयोः शास्त्रस्य च अर्थवत्वं करोमि इति। आत्मः स्वयं मूढः अन्यांश्च व्यामोहयति शास्त्रार्थसम्प्रदायरहितत्वात् श्रुतहानिम् अश्रुतकल्पनां च कुर्वन्। तस्मात् असम्प्रदायवित् सर्वशास्त्रविद् अपि मूर्खवद् एव उपेक्षणीयः। यत्तुक्तम् ईश्वरस्य क्षेत्रज्ञैकत्वे संसारित्वं प्राप्नोति, क्षेत्रज्ञानां च ईश्वरैकत्वे संसारिणः अभावात् संसाराभावप्रसङ्गः इति। एतौ दोषौ प्रत्युक्तौ विद्याविद्ययोः वैलक्षण्याभ्युपगमात् इति। कथम् अविद्यापरिकल्पितदोषेण तद्विषयं वस्तु पारमार्थिकं न दुष्यति इति। तथा च दृष्टान्तः दर्शितः। मरीच्यम्बसा ऊषरदेशो न पङ्कीक्रियते इति। संसारिणः अभावात् संसार अभावप्रसङ्गदोषः अपि संसारिणोः अविद्याकल्पितत्वोपपत्त्या प्रत्युक्तः। ननु अविद्यावत्वमेव क्षेत्रज्ञस्य संसारित्वदोषः। तत्कृतं च सुखित्वदुःखित्वादि प्रत्यक्षम् उपलभ्यते इति चेत् न। ज्ञेयस्य क्षेत्रधर्मत्वात् ज्ञातुः क्षेत्रज्ञस्य तत्कृतदोषानुपपत्तेः। यावत् किञ्चित् क्षेत्रज्ञस्य दोषजातम् अविद्यमानम् आसञ्जयसि, तस्य ज्ञेयत्व उपपत्तेः क्षेत्रधर्मत्वम् एव, न क्षेत्रज्ञधर्मत्वम्। न च तेन क्षेत्रज्ञः दुष्यति, ज्ञेयेन ज्ञातुः संसर्गानुपपत्तेः। यदि हि संसर्गः स्यात् ज्ञेयत्वम् एव न उपपद्येत। यदि आत्मनः धर्मः अविद्यावत्वं दुःखित्वादि च कथं भोः प्रत्यक्षम् उपलभ्यते, कथं वा क्षेत्रज्ञधर्मः। ज्ञेयं च सर्वं क्षेत्रं ज्ञातैव क्षेत्रज्ञः इति अवधारिते। अविद्यादुःखित्वादेः क्षेत्रज्ञविशेषणत्वं क्षेत्रज्ञधर्मत्वं तस्य च प्रत्यक्ष उपलभ्यत्वम् इति विरुद्धम् उच्यते अविद्यामात्रावष्टम्भात् केवलम्। अत्र आह सा अविद्या कस्य इति। यस्य दृश्यते तस्य एव। कस्य दृश्यते इति अत्र उच्यते अविद्या कस्य दृश्यते इति प्रश्नः निरर्थकः। कथं दृश्यते चेत् अविद्या तद्वन्तम् अपि पश्यसि। न च तद्वति उपलभ्यमाने सा कस्य इति प्रश्नोः युक्तः। न हि गोमती उपलभ्यमाने गावः कस्य इति प्रश्नः अर्थवान् भवति। ननु विषमो दृष्टान्तः। गवां तद्वतः च प्रत्यक्षत्वात् तत्सम्बन्धः अपि प्रत्यक्ष इति प्रश्नो निरर्थकः। न तथा अविद्या तद्वांश्च प्रत्यक्षौ, यतः प्रश्नः निरर्थकः स्यात्। अप्रत्यक्षेण अविद्यावता अविद्यासम्बन्धे ज्ञाते किं स्यात्। अविद्यायाः अनर्थहेतुत्वात् परिहर्तव्या स्यात्। यस्य अविद्या सः तां परिहरिष्यति। ननु ममैव अविद्या जानासि तर्हि अविद्यां तद्वन्तं च आत्मानं जानामि न तु प्रत्यक्षेण। अनुमानेन चेत् जानासि कथं सम्बन्धग्रहणम्। न हि तव ज्ञातुः ज्ञेयभूतया अविद्यया तत्काले सम्बन्धः ग्रहीतुं शक्यते। अविद्याया विषयत्वेनैव ज्ञातुः उपयुक्तत्वात्।
न च ज्ञातुः अविद्यायाश्च सम्बन्धस्य यः गृहीता ज्ञानं च अन्यत् तद्विषयं सम्भवति अनवस्था प्राप्तेः। यदि ज्ञात्रापि ज्ञेयसम्बन्धो ज्ञायते अन्यः ज्ञाता कल्प्यः स्यात् तस्य अपि अन्यः इति अनवस्था अपरिहार्या। यदि पुनः अविद्या ज्ञेया अन्यद्वा ज्ञेयं ज्ञेयमेव तथा ज्ञातापि ज्ञातैव न ज्ञेयं भवति। यदा च एवं अविद्या दुःखित्वाद्यैः न ज्ञातुः क्षेत्रज्ञस्य किंचित् दुष्यति। ननु अयम् एव दोषः यत् दोषवत् क्षेत्रविज्ञातृत्वं न च विज्ञानस्वरूपस्य एव अविक्रियस्य विज्ञातृत्वोपचारात्। यथा उष्णतामात्रेण अग्नेः तप्तिक्रियोपचारः तद्वत्। यथा अत्र भगवता क्रियाकारकफलात्मत्वाभावः आत्मने स्वत एव दर्शितः अविद्याध्यारोपितः एव क्रियाकारकादिः आत्मने उपचर्यते तथा तत्र तत्र य एनं वेत्त्यहन्तारं प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः नादत्ते कस्यचित् पापम् इत्यादि प्रकरणेषु दर्शितः। तथैव च व्याख्यातम् अस्माभिः उत्तरेषु च प्रकरणेषु दर्शयिष्यामः। हन्त तर्हि आत्मने क्रियाकारकफलात्मतायाः स्वतः अभावे अविद्यया च अध्यारोपितत्वे कर्माणि अविद्वत् कर्तव्यानि एव न विदुषाम् इति प्राप्तम्। सत्यम् एवं प्राप्तम् एतदेव च न हि देहभृता शक्यम् इत्यत्र दर्शयिष्यामः। सर्वशास्त्रार्थोपसंहार प्रकरणे च समासेन वे कौन्तेय निष्ठा ज्ञानस्य या परा इत्यत्र विशेषतः दर्शयिष्यामः। अलम् इह बहुप्रपञ्चनेन इति उपसंव्रियते। इदं शरीरम् इत्यादि श्लोकोपदिष्टस्य क्षेत्राध्यायर्थस्य संग्रहश्लोकः अयम् उपन्यस्यते। तत्क्षेत्रं यच्च इत्यादि व्याचिख्यासितस्य हि अर्थस्य संग्रह उपन्यासः न्यायः इति। तत्क्षेत्रं यच्च यादृक् च यद्विकार्यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। यत् निर्दिष्टम् इदं शरीरम् इति तत्शब्देन परामृशति। यच्च इदं निर्दिष्टं क्षेत्रं तत् यादृशं स्वज्ञैः धर्मैः। च शब्दः समुच्चयार्थः। यद्विकारी यः विकारः यस्य यत्तत् यद्विकारी यतः यस्मात् च यत् कार्यम् उत्पद्यते इति वाक्यशेषः। स च यः क्षेत्रज्ञः निर्दिष्टः सः यत् प्रभावः ये प्रभावाः उपाधिकृताः शक्तयः यस्य सः यत् प्रभावश्च। तत् क्षेत्रक्षेत्रज्ञयोः याथात्म्यं यथा विशेषितं समासेन संक्षेपेण मे मम वाक्यतः शृणु श्रुत्वा अवधारय इति अर्थः। तत् क्षेत्रक्षेत्रज्ञ याथात्म्यं विवक्षितं स्तौति श्रोतृबुद्धिप्ररोचनार्थम्। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। ऋषिभिः वसिष्ठादिभिः बहुधा बहुप्रकारं गीतं कथितं। छन्दोभिः छन्दांसि ऋगादीनि तैः छन्दोभिः विविधैः नानाभावैः नानाप्रकारैः पृथक्
विवेकतः गीतम्। किंच ब्रह्मसूत्रपदैश्च एव ब्रह्मणः सूचकानि वाक्यानि ब्रह्मसूत्राणि तैः पद्यते गम्यते ज्ञायते इति तानि पदानि उच्यन्ते। तैः एव च क्षेत्रक्षेत्रज्ञयाथात्म्यं गीतम् इति अनुवर्तते। आत्मेत्येवोपासीत इति एवम् आदिभिः ब्रह्मसूत्रपदैः आत्मा ज्ञायते। हेतुमद्भिः युक्तियुक्तैः विनिश्चितैः निस्संशयरूपैः निश्चित प्रत्ययोत्पादकैः इति अर्थः। स्तुत्या अभिमुखीभूताय अर्जुनाय आह भगवान् महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। महाभूतानि महान्ति च तानि सर्वविकारव्यापकत्वात् भूतानि च सूक्ष्माणि। स्थूलानि तु इन्द्रियगोचरशब्देन अभिधायिष्यन्ते। अहङ्कारः महाभूतकारणम् अहं प्रत्ययलक्षणम्। अहङ्कारकारणं बुद्धिः अध्यवसायलक्षणा। तत्कारणम् अव्यक्तम् एव च। न व्यक्तम् अव्यक्तम् अव्याकृतम् ईश्वरशक्तिः मम माया दुरत्यया इत्युक्तम्। एव शब्दः प्रकृत्यवधारणार्थः। एतावत्येव अष्टधा भिन्ना प्रकृतिः। च शब्दः भेदसमुच्चयार्थः। इन्द्रियाणि दश श्रोत्रादीनि पञ्च बुद्धि उत्पादकत्वात् बुद्धीन्द्रियाणि। वाक्पाण्यादीनि पञ्च कर्म निर्वर्तकत्वात् कर्मेन्द्रियाणि। तानि दश। एकञ्च क्यन्तत् मनः एकादशं संकल्पाद्यात्मकम्। पञ्च च इन्द्रियगोचराः शब्दादयो विषयाः। तानि एतानि सांख्याः चतुर्विंशतितत्त्वानि आचक्षते। इच्छा द्वेषः सुखं दुःखं संघातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा यज्जातीयं सुखहेतुम् अर्थम् उपलब्धवान् पूर्वं पुनः तज्जातीयम् उपलभमानः तम् आदातुम् इच्छति सुखहेतुरिति। सा इयम् इच्छा अन्तःकरणधर्मः ज्ञेयत्वात् क्षेत्रम्। तथा द्वेषः यज्जातीयम् अर्थम् दुःखहेतुत्वेन अनुभूतवान् पुनः तज्जातीयम् अर्थ उपलभमानः तम् द्वेष्टि। सोऽयम् द्वेषः ज्ञेयत्वात् क्षेत्रम् एव। तथा सुखम् अनुकूलम् प्रसन्नसत्त्वात्मकम् ज्ञेयत्वात् क्षेत्रम् एव। दुःखम् प्रतिकूलात्मकम् ज्ञेयत्वात् तदपि क्षेत्रम्। संगातः देहेन्द्रियाणां संवतिः। तस्याम् अभिव्यक्त्यान्तःकरणवृत्तिः तप्त इव लोहपिण्डे अग्निः आत्मचैतन्य आभासरसविद्वा चेतना। सा च क्षेत्रम् ज्ञेयत्वात्। धृतिः यया अवसादप्राप्तानि देहेन्द्रियाणि ध्रियन्ते सा च ज्ञेयत्वात् क्षेत्रम्। सर्व अंतःकरण धर्म उपलक्षणार्थम् इच्छादिग्रहणम्। यत उक्तम् उपसंहरति एतत् क्षेत्रं समासेन सविकारं सह विकारेण महद् आदिना उदाहृतम् उक्तम्। यस्य क्षेत्रभेदजातस्य संहतिः इदं शरीरं क्षेत्रम् इति उक्तम् तत् क्षेत्रं व्याख्यातं महाभूतादिभेदभिन्नं धृत्यन्तम्। क्षेत्रज्ञः वक्ष्यमाण विशेषणः। यस्य सप्रभावस्य क्षेत्रज्ञस्य परिज्ञानात् अमृतत्वं भवति तं ज्ञेयं यत्तत् प्रवक्ष्यामि।
इत्यादिना सविशेषणं स्वयम् एव वक्ष्यति भगवान्। अधुना तु तज्ज्ञानसाधनगणनम् अमानित्वादिलक्षणं यस्मिन् सति तज्ज्ञेयविज्ञाने योग्यः अधिकृतः भवति, यत्परः सन्न्यासी ज्ञाननिष्ठः उच्यते, तम् अमानित्वादिगणं ज्ञानसाधनत्वात् ज्ञानशब्दवाच्यं विदधाति भगवान्। अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः। अमानित्वं मानिनः भावः, मानिनत्वम् आत्मनः श्लाघनम्, तत् अभावः अमानित्वम्। अदम्भित्वम् स्वधर्मप्रकटीकरणं दम्भित्वम्, तत् अभावः अदम्भित्वम्। अहिंसा अहिंसनं प्राणिनाम् अपीडनम्, क्षान्तिः पर अपराधप्राप्तौ अविक्रिया। आर्जवम् रुजुभावः अवक्रत्वम्। आचार्योपासनं मोक्षसाधन उपदेष्टुः आचार्यस्य शुश्रूषादिप्रयोगेन सेवनम्। शौचं कायमलानां मृज्जलाभ्यां प्रक्षालनम्। अन्तश्च मनसः प्रतिपक्षभावनया रागादिमलानाम् अपनयनं शौचम्। स्थैर्यं स्थिरभावः मोक्षमार्गे एव कृत अध्यवसायत्वम्। आत्मविनिग्रहः आत्मनः अपकारकस्य आत्मशब्दवाच्यस्य कार्यकरणसङ्घातस्य विनिग्रहः। स्वभावेन सर्वतः प्रवृत्तस्य सन्मार्गे एव निरोधः आत्मविनिग्रहः। किञ्च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजरा व्याधि दुःखदोषानुदर्शनम्। इन्द्रियार्थेषु शब्दादिषु दृष्टादृष्टेषु भोगेषु विरागभावो वैराग्यम्। अनहङ्कारः अहङ्कार अभावः एव च जन्ममृत्युजरा व्याधि दुःखदोषानुदर्शनम्। जन्म च मृत्युश्च जरा च व्याधयश्च दुःखानि च तेषु जन्मादिदुःखान्तेषु प्रत्येकं दोष अनुदर्शनम्। जन्मनि गर्भवासयोनिद्वार निस्सरणं दोषः, तस्य दर्शनम् आलोचनम्। तथा मृत्यौ दोषानुदर्शनम्। तथा जरायां प्रज्ञाशक्ति तेजो निरोध दोषानुदर्शनम् परिभूतता च इति। तथा व्याधिषु शिरोरोगादिषु दोषानुदर्शनम्। तथा दुःखेषु अध्यात्म अधिभूत अधिदैव निमित्तेषु अथवा दुःखानि एव दोषः दुःखदोषः, तस्य जन्मादिषु पूर्ववत् अनुदर्शनम्। दुःखं जन्म दुःखं मृत्युः दुःखं जरा दुःखं व्याधयः। दुःखनिमित्तत्वात् जन्मादयः दुःखं न पुनः स्वरूपेण एव दुःखमिति। एवं जन्मादिषु दुःखदोषानुदर्शनात् देहेन्द्रियादि विषयभोगेषु वैराग्यम् उपजायते। ततः प्रत्यग् आत्मनि प्रवृत्तिः करणानाम् आत्मदर्शनाय। एवं ज्ञानहेतुत्वात् ज्ञानम् उच्यते जन्मादि दुःखदोषानुदर्शनम्। किञ्च असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यञ्च समचित्तत्वम् इष्टानिष्टोपपत्तिषु। असक्तिः सक्तिः संगनिमित्तेषु विषयेषु प्रीतिमात्रं तत् अभावः असक्तिः। अनभिष्वङ्गः अभिषु अंग अभावः। अभिष्वङ्गो नाम आसक्तिविशेष एव अनन्यात्मभावनालक्षणः। यथा अन्यस्मिन् सुखिनि दुःखिनि वा अहम् एव सुखी दुःखी च, जीवति मृते वा अहम् एव जीवामि मरिष्यामि च इति।
क्व इति आह पुत्रदारगृहादिषु पुत्रेषु दारेषु गृहेषु आदिग्रहणात् अन्येषु अपि अत्यन्तेष्टेषु दासवर्गादिषु तच्च उभयं ज्ञानार्थत्वात् ज्ञानम् उच्यते। नित्यञ्च समचित्तत्वं तुल्यचित्तता। क्व इष्टानिष्ट उपपत्तिषु इष्टानाम् अनिष्टानां च उपपत्तयः सम्प्राप्तयः तासु इष्टानिष्टोपपत्तिषु नित्यमेव तुल्यचित्तता। इष्टोपपत्तिषु न रुष्यति न कुप्यति च अनिष्टोपपत्तिषु तच्च एतत् नित्यं समचित्तत्वं ज्ञानम्। किंच मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि। मयि च ईश्वरे अनन्ययोगेन अपृथक् समाधिना न अन्यो भगवतो वासुदेवात् परः अस्ति अतः स एव नः गतिः इत्येवं निश्चिता अव्यभिचारिणी बुद्धिः अनन्ययोगः। तेन भजनं भक्तिः न व्यभिचरणशीला अव्यभिचारिणी सा च ज्ञानम्। विविक्तदेशसेवित्वं विविक्तः स्वभावतः संस्कारेण वा अशुच्यादिभिः सर्पव्याघ्रादिभिश्च रहितः अरण्य नदी पुलिन देवगृहादिभिः विविक्तो देशः तं सेवितुं शीलमस्य इति विविक्तदेशसेवी। तद्भावः विविक्तदेशसेवित्वम्। विविक्तेषु हि देशेषु चित्तं प्रसीदति यतः ततः आत्मादिभावना विविक्ते उपजायते। अतः विविक्तदेशसेवित्वं ज्ञानम् उच्यते। अरतिः अरमणं जनसंसदि जनानां प्राकृतानां संस्कारशून्यानाम् अविनीतानां संसत् समवायः जनसंसत्। न संस्कारवतां विनीतानां संसत् तस्याः ज्ञानोपकारकत्वात्। अतः प्राकृतजनसंसदि अरतिः ज्ञानार्थत्वात् ज्ञानम्। किंच अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यदन्तोऽन्यथा। अध्यात्मज्ञाननित्यत्वम् आत्मादिविषयं ज्ञानम् अध्यात्मज्ञानम्। तस्मिन् नित्यभावः नित्यत्वम्। अमानित्वादीनां ज्ञानसाधनानां भावना परिपाकनिमित्तं तत्त्वज्ञानम्। तस्य अर्थः मोक्षः संसार उपरमः। तस्य आलोचनं तत्त्वज्ञानार्थदर्शनम्। तत्त्वज्ञानफलालोचने हि तत्साधनानुष्ठाने प्रवृत्तिः स्याद् इति। एतत् अमानित्वादि तत्त्वज्ञानार्थदर्शनान्तमुक्तं ज्ञानम् इति प्रोक्तं ज्ञानार्थत्वात्। अज्ञानं यत् अतः अस्मात् यथोक्तात् अन्यथा विपर्ययेण। मानित्वं दम्भित्वं हिंसा अक्षान्तिः अनार्जवम् इत्यादि अज्ञानं विज्ञेयं परिहरणाय संसारप्रवृत्तिकारणत्वात् इति। यथोक्तेन ज्ञानेन ज्ञातव्यं किम् इति आकाङ्क्षायाम् आह ज्ञेयं यत्तत् इत्यादि। ननु यमाः नियमाश्च अमानित्वादयः न तैः ज्ञेयं ज्ञायते। न हि अमानित्वादि कस्यचित् वस्तुनः परिच्छेदकं दृष्टम्। सर्वत्रैव च यद्विषयं ज्ञानं तदेव तस्य ज्ञेयस्य परिच्छेदकं दृश्यते। न हि अन्यविषयेण ज्ञानेन अन्यत् उपलभ्यते यथा घटविषयेण ज्ञानेन अग्निः। न एष दोषः ज्ञाननिमित्तत्वात् ज्ञानम् उच्यते इति हि अवोचाम। ज्ञानसहकारणत्वाच्च
ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्त नासदुच्यते। ज्ञेयं ज्ञातव्यं यत् तत् प्रवक्ष्यामि प्रकर्षेण यथावत् वक्ष्यामि। किं फलं तत् इति प्ररोचनेन श्रोतुः अभिमुखीकरणाय आह। यत् ज्ञेयं ज्ञात्वा अमृतम् अमृतत्वम् अश्नुते न पुनः म्रियते इत्यर्थः। अनादिमत् आदिः यस्य अस्ति इति आदिमत्, न आदिमत् अनादिमत्। किन्तत् परं निरतिशयं ब्रह्म ज्ञेयम् इति प्रकृतम्। अत्र केचित् अनादिमत्परम् इति पदं छिन्दन्ति। बहुव्रीहिणा उक्ते अर्थे मतुपः आनर्थक्यम् अनिष्टं स्यात् इति। अर्थविशेषं च दर्शयन्ति। अहं वासुदेवाख्या पराशक्तिः यस्य तत् मत्परम् इति। सत्यमेवम् अपुनरुक्तं स्यात् अर्थः चेत् सम्भवति, न तु अर्थः सम्भवति ब्रह्मणः सर्वविशेषप्रतिषेधेन एव विजिज्ञापयिषितत्वात् न सत् न असद् उच्यते इति। विशिष्टशक्तिमत्वप्रदर्शनं विशेषप्रतिषेधश्च इति विप्रतिषिद्धम्। तस्मात् मतुपः बहुव्रीहिणा समानार्थत्वेऽपि प्रयोगः श्लोकपूरणार्थः। अमृतत्वफलं ज्ञेयं मया उच्यते इति प्ररोचनेन अभिमुखीकृत्य आह। न सत् तत् ज्ञेयम् उच्यते इति, न अपि असत् तत् उच्यते। ननु महता परिकरबन्धेन कण्ठरवेण उद्घुष्य ज्ञेयं प्रवक्ष्यामि इति अनुरूपमुक्तं न सत् न असद् उच्यते इति। न अनुरूपमेव उक्तं। कथं? सर्वासु हि उपनिषत्सु ज्ञेयं ब्रह्म नेति नेति अस्थूलम् अनणु इत्यादि विशेष प्रतिषेधेन एव निर्दिश्यते। न इदं तत् इति वाचः अगोचरत्वात्। ननु तदस्ति यद्वस्तु अस्ति शब्देन न उच्यते। अथ अस्ति शब्देन न उच्यते, न अस्ति तत् ज्ञेयम्। विप्रतिषिद्धं च ज्ञेयं तत् अस्ति शब्देन न उच्यते इति च। न तावन्नास्ति नास्ति बुद्ध्यविषयत्वात्। ननु सर्वाः बुद्ध्यः अस्ति नास्ति बुद्ध्यनुगताः एव। तत्र एवं सति ज्ञेयम् अपि अस्ति बुद्ध्यनुगतप्रत्ययविषयं वा स्यात्, नास्ति बुद्ध्यनुगतप्रत्ययविषयं वा स्यात्। न अतीन्द्रियत्वेन उभयबुद्ध्यनुगतप्रत्ययविषयत्वात्। यद्धि इन्द्रियगम्यं वस्तु घटादिकं तत् अस्ति बुद्धि अनुगतप्रत्ययविषयं वा स्यात्, नास्ति बुद्ध्यनुगतप्रत्ययविषयं वा स्यात्। इदं तु ज्ञेयम् अतीन्द्रियत्वेन शब्दैकप्रमाणगम्यत्वात् न घटादिवत् उभयबुद्धि अनुगतप्रत्ययविषयम् इति। अतः न सत्तनासत् इति उच्यते। यत्तु उक्तं विरुद्धम् उच्यते। ज्ञेयं तत् न सत्तन्नासदुच्यते इति। न विरुद्धम्, अन्यदेव तद्विदितादयो अविदतादधि इति श्रुतेः। श्रुतिरपि विरुद्धार्था इति चेत् यथा यज्ञाय शालामारभ्य यद्यमुष्मिन् लोके अस्ति वा न वेति इति एवम् इति चेत् न। विदिताभ्याम् अन्यत्वश्रुतेः अवश्य विज्ञेयार्थप्रतिपादनपरत्वात् यदि अमुष्मिन् इत्यादि तु विधिशेषः अर्थवादः। उपपत्तेश्च सदसदादिशब्दैः ब्रह्म न उच्यते इति। सर्वो हि शब्दः अर्थप्रकाशनाय प्रयुक्तः।
श्रूयमानश्च श्रोतृभिः जातिक्रियागुणसम्बन्धद्वारेण सङ्केतग्रहणसव्यपेक्षः अर्थं प्रत्याययति न अन्यथा अदृष्टत्वात्। तत् यथा गौः अश्वः इति वा जातितः, पचति पठति इति वा क्रियातः, शुक्लः कृष्णः इति वा गुणतः, धनी गोमान् इति वा सम्बन्धतः, न तु ब्रह्म जातिमत्। अतः न सद् आदि शब्दवाच्यम्। नापि गुणवत् येन गुणशब्देन उच्येत निर्गुणत्वात्, नापि क्रियाशब्दवाच्यं निष्क्रियत्वात्, निष्कलं निष्क्रियं शान्तम् इति श्रुतेः, न च सम्बन्धी एकत्वात्। अद्वयत्वात् अविषयत्वात् आत्मत्वाच्च न केनचित् शब्देन उच्यते इति युक्तं, यतो वाचो निवर्तन्ते इत्यादि श्रुतिभिश्च। सच्छब्द प्रत्यया विषयत्वात् असत्वाशंकायां ज्ञेयस्य सर्वप्राणिकरणोपाधिद्वारेण तत् अस्तित्वं प्रतिपादयन् तत् आशंकानिवृत्त्यर्थम् आह। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं, सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वतः पाणिपादं, सर्वतः पाणयः पादाश्च अस्य इति सर्वतः पाणिपादं तत् ज्ञेयम्। सर्वप्राणिकरण उपाधिभिः क्षेत्रज्ञस्य अस्तित्वं विभाव्यते। क्षेत्रज्ञस्य क्षेत्रोपाधितः उच्यते। क्षेत्रञ्च पाणिपादादिभिः अनेकधा भिन्नम्। क्षेत्र उपाधिभेदकृतं विशेषजातं मिथ्यैव क्षेत्रज्ञस्य इति तद् अपनयनेन ज्ञेयत्वम् उक्तं, न सत् न असद् उच्यते इति। उपाधिकृतं मिथ्यारूपम् अपि अस्तित्व अधिगमाय ज्ञेयधर्मवत् परिकल्प्य उच्यते सर्वतः पाणिपादम् इति। तथा हि सम्प्रदायविदां वचनम् अध्यारोप अपवादाभ्यां निष्प्रपञ्चं प्रपञ्चयते इति। सर्वत्र सर्वदेह अवयत्वेन गम्यमानाः पाणिपादादयः ज्ञेयशक्तिसद्भावनिमित्तस्वकार्याः इति ज्ञेयसद्भावे लिङ्गानि ज्ञेयस्य इति उपचारतः उच्यन्ते। तथा व्याख्येयम् अन्यत्। सर्वतः पाणिपादं तत् ज्ञेयम्। सर्वतोक्षिशिरोमुखं, सर्वतः अक्षीणि शिरांसि मुखानि च यस्य तत् सर्वतोक्षिशिरोमुखम्। सर्वतः श्रुतिमत्, श्रुतिः श्रवणेन्द्रियं तत् यस्य तत् श्रुतिमत्। लोके प्राणिनिकाये सर्वम् आवृत्य संव्याप्य तिष्ठति, स्थितिं लभते। उपाधिभूत पाणिपादादि इन्द्रियादि अध्यारोपणात् ज्ञेयस्य तद्वत्ताशंका मा भूत् इति एवम् अर्थः श्लोकारम्भः। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च। सर्वेन्द्रियगुणाभासं, सर्वाणि च तानि इन्द्रियाणि श्रोत्रादीनि बुद्धीन्द्रिय कर्मेन्द्रियाख्यानि अंतःकरणे च बुद्धिमनसि ज्ञेयोपाधित्वस्य तुल्यत्वात् सर्वेन्द्रियग्रहणेन गृह्यन्ते। अपि च अंतःकरण उपाधिद्वारेण एव श्रोत्रादीनाम् अपि उपाधित्वम् इति। अतः अंतःकरण बहिष्करणोपाधिभूतैः सर्वेन्द्रियगुणैः अध्यवसाय संकल्प श्रवणवचनादिभिः अवभासते इति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियव्यापारैः व्यापृतम् इव तत् ज्ञेयम् इति अर्थः। ध्यायतीव लेलायतीव इति श्रुतेः।
कस्मात् पुनः कारणात् न व्यापृतम् एव इति गृह्यते इति अतः आह सर्वेन्द्रिय विवर्जितम् सर्वकरणरहितम् इति अर्थः। अतः न करणव्यापारैः व्यापृतम् तत् ज्ञेयम्। यस्तु अयम् मन्त्रः अपाणिपादो जवनो गृहीता पश्यत्यचक्षुः स शृणोत्यकरणः इत्यादिः। स सर्वेन्द्रिय उपाधि गुणान् नुगुण्य भजनशक्तिमत् तज्ज्ञेयम् इति एवं प्रदर्शनार्थः, न तु साक्षादेव जवनादिक्रियावत्त्वप्रदर्शनार्थः। अन्धो मणिमन् अविन्दत् इत्यादि मंत्रार्थत्वात् तस्य मंत्रस्य अर्थः। यस्मात् सर्वकरणवर्जितं ज्ञेयं तस्मात् असक्तं सर्वसंश्लेषवर्जितम्। यद्यपि एवं तथापि सर्वभृच्च एव। सदास्पदं हि सर्वं सर्वत्र सद्बुद्धयनुगमात्। न हि मृगतृष्णाकदयोऽपि निरास्पदाः भवन्ति। अतः सर्वभृत् सर्वं बिभर्ति इति। स्यात् इदं च अन्यत् ज्ञेयस्य सत्त्वादिगमद्वारं निर्गुणं सत्त्वरजस्तमांसि गुणाः तैः वर्जितं तत् ज्ञेयम्। तथापि गुणभोक्तृ च गुणानां सत्त्वरजस्तमसां शब्दादिद्वारेण सुख दुःख मोह आकारपरिणतानां भोक्तृ च उपलब्धृ च तत् ज्ञेयम् इति अर्थः। किंच बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत्। बहिः त्वक्पर्यन्तं देहम् आत्मत्वेन अविद्याकल्पितम् अपेक्ष्य तमेव अवधिं कृत्वा बहिः उच्यते। तथा प्रत्यग् आत्मानम् अपेक्ष्य देहमेव अवधिं कृत्वा अन्तः उच्यते। बहिरन्तश्च इत्युक्ते मध्ये अभावे प्राप्ते इदमुच्यते अचरं चरमेव च। यत् चराचरं देहाभासम् अपि तदेव ज्ञेयं यथा रज्जुसर्पाभासः। यदि अचरं चरमेव च स्यात् व्यवहारविषयं सर्वं ज्ञेयं किमर्थम् इदम् इति सर्वैः न विज्ञेयम् इति उच्यते। सत्यं सर्वाभासं तत्, तथापि व्योमवत् सूक्ष्मम्। अतः सूक्ष्मत्वात् स्वेन रूपेण तद् ज्ञेयम् अपि अविज्ञेयम् अविदुषाम्। विदुषां तु आत्मैवेदं सर्वं ब्रह्मैवेदं सर्वम् इत्यादि प्रमाणतः नित्यं विज्ञातम्। अविज्ञाततया दूरस्थं वर्षसहस्रकोट्यापि अविदुषाम् अप्राप्यत्वात्। अन्तिके च तत् आत्मत्वात् विदुषाम्। किंच अविभक्तं च भूतेषु विभक्तम् इव च स्थितम् भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णु प्रभविष्णु च। अविभक्तं च प्रतिदेहं व्योमवत् तत् एकम्। भूतेषु सर्वप्राणिषु विभक्तम् इव च स्थितं देहेषु इव विभाव्यं मानत्वात्। भूतभर्तृ च भूतानि बिभर्ति इति तज्ज्ञेयं भूतभर्तृ च स्थितिकाले। प्रलयकाले ग्रसिष्णु ग्रसनशीलम्। उत्पत्तिकाले प्रभविष्णु च प्रभविनशीलं तत् यथा रज्ज्वादिः सर्पादेः मिथ्याकल्पितस्य। किंच सर्वत्र विद्यमानम् अपि सत् न उपलभ्यते चेत् ज्ञेयं तमः तर्हि न। किं तर्हि ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते। ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्याधिष्ठितम्। ज्योतिषाम्
आदित्यादीनामपि तज्ज्ञेयं ज्योतिः आत्मचैतन्यज्योतिषा इद्धानि हि आदित्यादीनि ज्योतिंषि दीप्यन्ते येन सूर्यस्तपति तेजसेद्धः तस्य भासा सर्वमिदं विभाति इत्यादि श्रुतिभ्यः स्मृतेश्च इह एव यदादित्यगतं तेजः इत्यादेः तमसः अज्ञानात् परम् अस्पृष्टम् उच्यते ज्ञानादेः दुस्सम्पादनबुद्ध्या प्राप्तौ अवसादस्य उत्तम्भनार्थम् आह ज्ञानम् अमानित्वादि ज्ञेयं ज्ञेयं यत् तत् प्रवक्ष्यामि इत्यादिना उक्तम् ज्ञानगम्यं ज्ञेयमेव ज्ञातं सत् ज्ञानफलम् इति ज्ञानगम्यम् उच्यते ज्ञायमानं तु ज्ञेयम् तत् एतत् त्रयमपि हृदि बुद्धौ सर्वस्य प्राणिजातस्य विष्ठितं विशेषेण स्थितम् तत्रैव हि त्रयं विभाव्यते यथा उक्तार्थोपसंहारार्थः अयं श्लोकः आरभ्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं च उक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति एवं क्षेत्रं महाभूतादिधृत्यन्तं तथा ज्ञानम् अमानित्वादि तत्त्वज्ञानार्थदर्शनपर्यन्तं ज्ञेयं च ज्ञेयं यत् तत् इत्यादि तमसः परमुच्यते इत्येवम् अन्तम् उक्तं समासतः संक्षेपतः एतावान् सर्वः हि वेदार्थः गीतार्थश्च उपसंहृत्य उक्तः अस्मिन् सम्यक् दर्शने कः अधिक्रियते इति उच्यते मद्भक्तः मयि ईश्वरे सर्वज्ञे परमगुरौ वासुदेवे समर्पित सर्वात्मभावः यत् पश्यति शृणोति स्पृशति वा सर्वमेव भगवान् वासुदेवः इत्येवं ग्रहाविष्टबुद्धिः मद्भक्तः स एतत् यथोक्तं सम्यक् दर्शनं विज्ञाय मद्भावाय मम भावः मद्भावः परमात्मभावः तस्मै मद्भावाय उपपद्यते मोक्षं गच्छति तत्र सप्तमे ईश्वरस्य द्वे प्रकृति उपन्यस्ते परापरे क्षेत्रक्षेत्रज्ञलक्षणे एतद् योनीनि भूतानि इति च उक्तम् क्षेत्रक्षेत्रज्ञप्रकृतिद्वययोनित्वं कथं भूतानाम् इति अयम् अर्थः अधुना उच्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव ईश्वरस्य प्रकृति तौ प्रकृतिपुरुषौ उभावपि अनादि विद्धि न विद्यते आदिः ययोः तौ अनादि नित्येश्वरत्वात् ईश्वरस्य तत्प्रकृत्योरपि युक्तं नित्यत्वेन भवितुम् प्रकृतिद्वयवत्वमेव हि ईश्वरस्य ईश्वरत्वम् याभ्यां प्रकृतिभ्यां ईश्वरः जगदुत्पत्तिस्थितिप्रलयहेतुः ते द्वे अनादि सत्यौ संसारस्य कारणम् न आदि अनादि इति तत्पुरुषसमासं केचित् वर्णयन्ति तेन हि किल ईश्वरस्य कारणत्वं सिद्ध्यति यदि पुनः प्रकृतिपुरुषावेव नित्यौ स्यातां तत्कृतमेव जगत् न ईश्वरस्य जगतः कर्तृत्वम् तत् असत् प्राक् प्रकृतिपुरुषयोः उत्पत्तेः ईशितव्याभावात् ईश्वरस्य अनीश्वरत्वप्रसंगात् संसारस्य निर्निमित्तत्वे अनिर्मोक्षप्रसंगात् शास्त्रानर्थक्यप्रसंगात् बन्धमोक्षाभावप्रसंगाच्च नित्यत्वे पुनः ईश्वरस्य प्रकृत्योः सर्वम् एतत् उपपन्नं भवेत् कथम्
विकारांश्च गुणांश्चैव वक्ष्यमाणान् विकारान् बुद्ध्यादिदेहेन्द्रियान्तान् गुणांश्च सुखदुःख मोह प्रत्ययाकार परिणतान् विद्धि जानीहि प्रकृतिसंभवान्। प्रकृतिः ईश्वरस्य विकार कारणशक्तिः त्रिगुणात्मिका माया। सा संभवो येषां विकाराणागां गुणानां च तान् विकारान् गुणांश्च विद्धि प्रकृतिसंभवान् प्रकृति परिणामान्। के पुनः ते विकाराः गुणाश्च प्रकृतिसंभवाः। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। यत् पुरुषस्य सुखदुःखानां भोक्तृत्वं संसारित्वम् इति उक्तं तस्य तत् किन्निमित्तम् इति उच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः भोक्ता प्रकृतिस्थः प्रकृतौ अविद्यालक्षणायां कार्यकरणरूपेण परिणतायां स्थितः प्रकृतिस्थः प्रकृतिम् आत्मत्वेन गतः इति एतत् हि यस्मात् तस्मात् भुङ्क्ते उपलभते इत्यर्थः। प्रकृतिजान् प्रकृतितः जातान् सुखदुःख मोहाकाराभिव्यक्तान् गुणान् सुखी दुःखी मूढः पंडितः अहम् इत्येवम्। सत्यामपि अविद्यायां सुखदुःखमोहेषु गुणेषु भुज्यमानेषु यः संगः आत्मभावः संसारस्य सः प्रधानं कारणं जन्मनः। सः यथा कामो भवति तत् क्रतुर्भवति इत्यादि श्रुतेः। तद् एतत् आह कारणं हेतुः गुणसंगः गुणेषु संगः अस्य पुरुषस्य भोक्तुः सदसद्योनिजन्मसु सत्यश्च असत्यश्च योनयः सदसद्योनयः तासु सदसद्योनिषु जन्मानि सदसद्योनिजन्मानि तेषु सदसद्योनिजन्मसु विषयभूतेषु कारणं गुणसंगः अथवा सदसद्योनिजन्मसु अस्य संसारस्य कारणं गुणसंगः इति संसारपदम् अध्याहार्यम्। सद्योनः योनयः देवादियोनयः असद्योनयः पश्वादियोनयः। सामर्थ्यात् सदसद्योनयः मनुष्ययोनयोऽपि अविरुद्धाः द्रष्टव्याः। एतत् उक्तं भवति प्रकृतिस्थत्वाख्या अविद्या गुणेषु च संगः कामः संसारस्य कारणम् इति। तच्च परिवर्जनाय उच्यते। अस्य च निवृत्तिकारणं ज्ञानवैराग्ये ससन्न्यासे गीताशास्त्रे प्रसिद्धम्। तच्च ज्ञानं पुरस्तात् उपन्यस्तं क्षेत्रक्षेत्रज्ञविषयं यज्ञात्वामृतमश्नुते इति। उक्तं च अन्य अपोहेन अतद्धर्माध्यारोपेण च। तस्यैव पुनः साक्षात् निर्देशः क्रियते। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। उपद्रष्टा समीपस्थः सन् द्रष्टा स्वयं अव्यापृतः। यथा ऋत्विग्यजमानेषु यज्ञकर्तव्यव्यापृतेषु तटस्थः अन्यः अव्यापृतः यज्ञविद्याकुशलः ऋत्विग् यजमानव्यापारगुणदोषाणाम् ईक्षिता। तद्वच्च कार्यकरणव्यापारेषु अव्यापृतः अन्यः तद्विलक्षणः तेषां कार्यकरणानां सव्यापाराणां सामीप्येन द्रष्टा उपद्रष्टा। अथवा देहचक्षुर्मनोबुद्ध्यात्मानः द्रष्टारः तेषां बाह्यः द्रष्टा देहः। ततः आरभ्य अन्तरतम्
अंतरतमः च प्रत्यक् समीपे आत्मा द्रष्टा। यतः परः अंतरतमः न अस्ति द्रष्टा, सः अतिशय सामीप्येन द्रष्टृत्वात् उपद्रष्टा स्यात्। यज्ञ उपद्रष्टृत्वद्वा सर्वविषयीकरणात् उपद्रष्टा। अनुमन्ता च अनुमननं कुर्वत्सु तत्क्रियासु परितोषः तत्कर्ता अनुमन्ता च। अथवा अनुमन्ता कार्यकरण प्रवृत्तिषु स्वयं अप्रवृत्तः अपि प्रवृत्त इव तद् अनुकूलः विभाव्यते तेन अनुमन्ता। अथवा प्रवृत्तान् स्वव्यापारेषु तत्साक्षिभूतः कदाचित् अपि न निवारयति इति अनुमन्ता। भर्ता भरणं नाम देहेन्द्रिय मनोबुद्धीनां संवतानां चैतन्य आत्मपारार्थ्येन निमित्तभूतेन चैतन्य आभासानां यत् स्वरूपधारणं तत् चैतन्य आत्मकृतम् एव इति भर्ता आत्मा इति उच्यते। भोक्ता अग्नि उष्णवत् नित्य चैतन्य स्वरूपेण बुद्धेः सुखदुःखमोहात्मकाः प्रत्ययाः सर्वविषय विषयाः चैतन्यात्मग्रस्ता इव जायमानाः विभक्ताः विभाव्यन्ते इति भोक्ता आत्मा उच्यते। महेश्वरः सर्वात्मत्वात् स्वतन्त्रत्वाच्च महान् ईश्वरश्च इति महेश्वरः। परमात्मा देहादीनां बुद्ध्यन्तानां प्रत्यगात्मत्वेन कल्पितानाम् अविद्यया परमः उपद्रष्टृत्वादिलक्षणः आत्मा इति परमात्मा। सः अतः परमात्मा इति अनेन शब्देन च अपि उक्तः कथितः श्रुतौ। क्व असौ? अस्मिन् देहे पुरुषः परः अव्यक्तात्। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः इति यः वक्ष्यमाणः। क्षेत्रज्ञं चापि मां विद्धि इति उपन्यस्तः व्याख्याय उपसंवृत्तश्च तमेतं यथोक्तलक्षणम् आत्मानम्। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। यः एवं यथोक्तप्रकारेण वेत्ति पुरुषं साक्षात् अहम् इति प्रकृतिं च यथोक्ताम् अविद्यालक्षणां गुणैः स्वविकारैः सह निवर्तिताम् अभावम् आपादितां विद्यया सर्वथा सर्वप्रकारेण वर्तमानः अपि सः भूयः पुनः पतिते अस्मिन् विद्वच्छरीरे देहान्तराय न अभिजायते न उत्पद्यते देहान्तरं न गृह्णाति इति अर्थः। अपि शब्दात् किमु वक्तव्यं स्ववृत्तस्थो न जायते इति अभिप्रायः। ननु यद्यपि ज्ञानोत्पत्ति अनन्तरं पुनर्जन्माभाव उक्तः तथापि प्राक् ज्ञानोत्पत्तेः कृतानां कर्मणाम् उत्तरकालभाविनां च यानि च अतिक्रान्तानेकजन्मकृतानि तेषां च फलम् अदत्त्वा नाशो न युक्त इति स्युः त्रीणि जन्मानि कृतविप्रनाशो हि न युक्त इति यथा फले प्रवृत्तानाम् आरब्धजन्मनां कर्मणां न च कर्मणां विशेषः अवगम्यते। तस्मात् त्रिप्रकाराणि अपि कर्माणि त्रीणि जन्मानि आरभेरन् संवतानि वा सर्वाणि एकं जन्म आरभेरन्। अन्यथा कृतविनाशे सति सर्वत्र अनाश्वासप्रसंगः शास्त्रानर्थक्यं च स्यात्। इत्यतः इदम् अयुक्तम् उक्तं न स भूयोऽभिजायते इति। न क्षीयन्ते च अस्य कर्माणि ब्रह्म वेद ब्रह्मैव भवति तस्य तावदेव चिरम् इषिकातूलवत् सर्वाणि कर्माणि प्रदूयन्ते इत्यादि श्रुतिशतेभ्यः उक्तो विदुषः सर्वकर्मदाहः।
इह अपि च उक्तः यथैधांसि इत्यादिना सर्वकर्मदाहः वक्ष्यति च। उपपत्तेश्च अविद्याकामक्लेश बीजनिमित्तानि हि कर्माणि जन्मान्तराङ्कुरम् आरभन्ते। इह अपि च साहङ्काराभिसन्धीनि कर्माणि फलारम्भकाणि न इतराणि इति तत्र तत्र भगवता उक्तम्। बीजानि अग्नि उपदग्धानि न रोहन्ति यथा पुनः ज्ञानदग्धैस्तथा क्लेशैः न आत्मा सम्पद्यते पुनः इति च। अस्तु तावत् ज्ञानोत्पत्ति उत्तरकालकृतानां कर्मणां ज्ञानेन दाहः ज्ञानसहभावित्वात् न तु इह जन्मनि ज्ञानोत्पत्तेः प्राक् कृतानां कर्मणाम् अतीतजन्मकृतानां च दाहः युक्तः। न सर्वकर्माणि इति विशेषणात् ज्ञानोत्तरकालभाविनाम् एव सर्वकर्मणाम् इति चेत् न। संकोचे कारण अनुपपत्तेः यत्तु उक्तम् यथा वर्तमान जन्म आरम्भकाणि कर्माणि न क्षीयन्ते फलदानाय प्रवृत्तानि एव सत्यपि ज्ञाने तथा अनारब्ध फलानाम् अपि कर्मणां क्षयो न युक्तः इति। तत् असत्। कथं तेषां मुक्तेषु वत् प्रवृत्तफलत्वात्। यथा पूर्वं लक्ष्यवेधाय मुक्तः इषुः धनुषः लक्ष्यवेधोत्तर कालम् अपि आरब्धवेगक्षयात् पतनेन एव निवर्तते। एवं शरीरारम्भकं कर्म शरीरस्थितिप्रयोजने निवृत्ते अपि संस्कारवेगक्षयात् पूर्ववत् वर्तते एव। यथा स एव इषुः प्रवृत्तिनिमित्ताना आरब्धवेगस्तु अमुक्तो धनुषि प्रयुक्तः अपि उपसंह्रियते तथा अनारब्धफलानि कर्माणि स्वाश्रयस्थान्येव ज्ञानेन निर्बीजक्रियन्ते इति। पतिते अस्मिन् विद्वच्छरीरे न स भूयः अभिजायते इति युक्तम् एव उक्तम् इति सिद्ध्यम्। अत्र आत्मदर्शने उपायविकल्पाः इमे ध्यानादयः उच्यन्ते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे। ध्यानेन ध्यानं नाम शब्दादिभ्यो विषयेभ्यः श्रोत्रादीनि करणानि मनसि उपसंवृत्य मनश्च प्रत्यक्षेतयितरि एकाप्रतया यत् चिन्तनं तत् ध्यानम्। तथा ध्यायतीव बकः क्षेत्र क्षेत्रज्ञयोः विषयविषयिणोः भिन्नस्वभावयोः इतरेतर तद्धर्माध्यासलक्षणः संयोगः क्षेत्र क्षेत्रज्ञ स्वरूप विवेकाभावनिबन्धनः रज्जुशुक्तिकादीनां तद्विवेकज्ञानाभावात् अध्यारोपित सर्परजतादि संयोगवत्। सः अयम् अध्यासस्वरूपः क्षेत्रक्षेत्रज्ञसंयोगः मिथ्याज्ञानलक्षणः। यथा शास्त्रं क्षेत्रक्षेत्रज्ञलक्षणभेदपरिज्ञानपूर्वकं प्राक् दर्शितरूपात् क्षेत्रात् मुञ्जादिव इषिकां यथोक्तलक्षणं क्षेत्रज्ञं प्रविभज्य न सत् न असत् उच्यते इति अनेन निरस्त सर्वोपाधिविशेषं ज्ञेयं ब्रह्मस्वरूपेण यः पश्यति क्षेत्रं च मायानिर्मित हस्ति स्वप्न दृष्ट वस्तु गन्धर्वनगरादिवत् असद् एव सद् इव अवभासते इति एवं निश्चित विज्ञानः यः तस्य यथोक्त सम्यक् दर्शन विरोधात् अपगच्छति मिथ्याज्ञानम्।
तस्य जन्महेतोः अपगमात् य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह इति अनेन विद्वान् भूयः न अभिजायते इति यत् उक्तं तत् उपपन्नम् उक्तम्। न स भूयो विजायते इति सम्यक् दर्शनफलम् अविद्यादि संसारबीजनिवृत्तिद्वारेण जन्माभावः उक्तः। जन्मकारणं च अविद्यानिमित्तकः क्षेत्रक्षेत्रज्ञसंयोगः उक्तः। अतः तस्याः अविद्यायाः निवर्तकं सम्यक् दर्शनम् उक्तम् अपि पुनः शब्दान्तरेण उच्यते। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। समं निर्विशेषं तिष्ठन्तं स्थितिं कुर्वन्तं क्व सर्वेषु समस्तेषु भूतेषु ब्रह्मादिस्थावरान्तेषु प्राणिषु कं परमेश्वरं देहेन्द्रिय मनोबुद्धिव्यक्तात्मनः अपेक्ष्य परमेश्वरः तं सर्वेषु भूतेषु समं तिष्ठन्तं तानि विशनष्टि विनश्यत्सु इति तञ्च परमेश्वरम् अविनश्यन्तम् इति भूतानां परमेश्वरस्य च अत्यन्तवैलक्षण्य प्रदर्शनार्थम्। कथं सर्वेषां हि भावविकाराणां जनिलक्षणः भावविकारो मूलम्। जन्मोत्तरकालभाविनः अन्ये सर्वे भावविकाराः विनाशान्ताः। विनाशात् परो न कश्चित् अस्ति भावविकारः भावाभावात्। सति हि धर्मिणी धर्माः भवन्ति। अतः अन्त्यभावविकाराभावानुवादेन पूर्वभाविनः सर्वे भावविकाराः प्रतिषिद्धाः भवन्ति सहकार्यैः। तस्मात् सर्वभूतैः वैलक्षण्यम् अत्यन्तम् एव परमेश्वरस्य सिद्धं निर्विशेषत्वम् एकत्वं च। यः एवं यथोक्तं परमेश्वरं पश्यति सः पश्यति। ननु सर्वः अपि लोकः पश्यति किं विशेषणेन इति। सत्यं पश्यति किन्तु विपरीतं पश्यति। अतः विषनष्टि स एव पश्यति इति। यथा तिमिरदृष्टिः अनेकं चन्द्रं पश्यति तम् अपेक्ष्य एकचन्द्रदर्शी विशिष्यते स एव पश्यति इति। तथा इह अपि एकम् अविभक्तं यथोक्तम् आत्मानं यः पश्यति सः विभक्तानेकात्मविपरीतदर्शिभ्यः विशिष्यते स एव पश्यति इति। इतरे पश्यन्तः अपि न पश्यन्ति विपरीतदर्शित्वात् अनेकचन्द्रदर्शिवत् इति अर्थः। यथोक्तस्य सम्यक् दर्शनस्य फलवचनेन स्तुतिः कर्तव्या इति श्लोकः आरभ्यते। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हिनस्त्यात्मनामात्मानं ततो याति परां गतिम्। समं पश्यन् उपलभमानः हि यस्मात् सर्वत्र सर्वभूतेषु समवस्थितं तुल्यतया अवस्थितम् ईश्वरम् अतीतानन्तरश्लोकोक्तलक्षणम् इति अर्थः। समं पश्यन् किं न हिनस्ति हिंसां न करोति आत्मना स्वेनैव स्वमात्मानं ततः तद् अहिंसनात् याति परां प्रकृष्टां गतिं मोक्षाख्याम्। ननु न एव कश्चित् प्राणी स्वयं स्वम् आत्मानं हिनस्ति। कथम् उच्यते अप्राप्तं न हिनस्ति इति। यथा न पृथिव्याम् अग्निः चेतव्यो नान्तरिक्षे इत्यादि। न एष दोषः अज्ञानाम् आत्मतिः आत्मतिरस्करण उपपत्तेः। सर्वो हि अज्ञः अत्यन्तप्रसिद्धं साक्षात् अपरोक्षात् आत्मानं तिरस्कृत्य अनात्मानम् आत्मत्वेन परिगृह्य तमपि
धर्म अधर्मौ कृत्वा उपात्तम् आत्मानं हत्वा अन्यम् आत्मानम् उपादत्ते। नवम तं च एवं हत्वा अन्यम् एवं तमपि हत्वा अन्यम् इति एवम् उपात्तम् उपात्तम् आत्मानं हन्ति इति आत्मः सर्वः अज्ञः। यस्तु परमार्थात्मा असौ अपि सर्वदा अविद्यया हत एव विद्यमानफलाभावात् इति सर्वे आत्महनः एव अविद्वांसः। यस्तु इतरः यथोक्तात्मदर्शी सः उभयथापि आत्मना आत्मानं न हन्ति ततः याति पराङ्गतिं यथोक्तं फलं तस्य भवति इति अर्थः। सर्वभूतस्थं ईश्वरं समं पश्यन् न हिनस्ति आत्मना आत्मानम् इति उक्तम्। तत् अनुपपन्नं स्वगुणकर्मवैलक्षण्यभेदभिन्नेषु आत्मसु इति एतत् आशङ्क्य आह। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। प्रकृतिः भगवतः माया त्रिगुणात्मिका। मायान्तु प्रकृतिं विद्यात् इति मन्त्रवर्णात्। तया प्रकृत्यैव च न अन्येन महदादि कार्यकारणाकारपरिणतया कर्माणि वाङ्मनःकायारभ्यानि क्रियमाणानि निर्वर्त्यमानानि सर्वशः सर्वप्रकारैः यः पश्यति उपलभते तथा आत्मानं क्षेत्रज्ञम् अकर्तारं सर्व उपाधि विवर्जितं सः पश्यति सः परमार्थदर्शी इति अभिप्रायः। निर्गुणस्य अकर्तुः निर्विशेषस्य आकाशस्य इव भेदे प्रमाण अनुपपत्तिः इति अर्थः। पुनरपि तदेव सम्यक् दर्शनं शब्दान्तरेण प्रपञ्चयति। यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। यदा यस्मिन् काले भूतपृथग्भावं भूतानां पृथग्भावं पृथक्त्वम् एकस्मिन् आत्मनि स्थितम् एकस्थम् अनुपश्यति शास्त्राचार्योपदेशम् अनु आत्मानं प्रत्यक्षत्वेन पश्यति आत्मैव इदं सर्वम् इति। तत एव च तस्मात् एव च विस्तारम् उत्पत्तिं विकासम् आत्मतः प्राण आत्मत आशा आत्मतः स्मर आत्मत आकाश आत्मतस्तेज आत्मत आप आत्मत आविर्भाव तिरोभाव अवात्मतः अन्नम् इति एवम् आदिप्रकारैः विस्तारं यदा पश्यति ब्रह्म सम्पद्यते ब्रह्म एव भवति तदा तस्मिन् काले इत्यर्थः। एकस्य आत्मानः सर्वदेहात्मत्वे तद्दोषसम्बन्धे प्राप्ते इदम् उच्यते। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। अनादित्वात् अनादेः भावः अनादित्वम् आदिः कारणम् तत् यस्य न अस्ति तत् अनादि। यद्धि आदिमत् तत् स्वेन आत्मना व्येति। अयन्तु अनादित्वात् निरवयव इति कृत्वा न व्येति। तथा निर्गुणत्वात् सगुणो हि गुणव्ययात् व्येति। अयन्तु निर्गुणत्वाच्च न व्येति इति परमात्मा अयम् अव्ययः न अस्य व्ययो विद्यते इति अव्ययः। यत एवम् अतः शरीरस्थः अपि शरीरेषु आत्मनः उपलब्धिः भवति इति शरीरस्थः उच्यते तथापि न करोति। तत् अकरणात् एव तत्फलेन न लिप्यते।
यो हि कर्ता सः कर्मफलेन लिप्यते। अयन्तु अकर्ता अतः न फलेन लिप्यते इत्यर्थः। कः पुनः देहेषु करोति लिप्यते च? यदि तावत् अन्यः परमात्मनः देही करोति लिप्यते च, ततः इदम् अनुपपन्नम् उक्तम् क्षेत्रज्ञेश्वरैकत्वं क्षेत्रज्ञं चापि मां विद्धि इत्यादि। अथ नास्ति ईश्वराद् अन्यो देही कः करोति लिप्यते च इति वाच्यम्। परो वा नास्ति इति सर्वथा दुर्विज्ञेयं दुर्वाच्यं च इति भगवत्प्रोक्तम् औपनिषदं दर्शनं परित्यक्तं वैशेषिकैः सांख्यार्हत बौद्धैश्च। तत्र अयं परिहारो भगवता स्वेनैव युक्तः स्वभावस्तु प्रवर्तते इति। अविद्यामात्रस्वभावो हि करोति लिप्यते इति व्यवहारो भवति, न तु परमार्थत एकस्मिन् परमात्मनि तत् अस्ति। अतः एतस्मिन् परमार्थ सांख्यदर्शने स्थितानां ज्ञाननिष्ठानां परमहंस परिव्राजकानां तिरस्कृत अविद्याव्यवहाराणां कर्माधिकारो न अस्ति इति तत्र तत्र दर्शितं भगवता। किम् इव न करोति न लिप्यते इति अत्र दृष्टान्तम् आह। यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते। यथा सर्वगतं व्यापि अपि सत् सौक्ष्म्यात् सूक्ष्मभावात् आकाशं खं न उपलिप्यते न संबध्यते सर्वत्र अवस्थितः देहे तथा आत्मा न उपलिप्यते। किंच यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। यथा प्रकाशति अवभासयति एकः कृत्स्नं लोकम् इमं रविः सविता आदित्यः, तथा तद्वत् महाभूतादिधृत्यन्तं क्षेत्रम् एकः सन् प्रकाशयति। कः क्षेत्री परमात्मा इत्यर्थः। रविदृष्टान्तः अत्र आत्मनः उभयार्थोऽपि भवति। रविवत् सर्वक्षेत्रेषु एक एव आत्मा अलेपकश्च इति। समस्त अध्यायार्थ उपसंहारार्थः अयं श्लोकः। क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षञ्च ये विदुर्यान्ति ते परम् इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे प्रकृतिपुरुषविवेकयोगो नाम त्रयोदशोऽध्यायः। क्षेत्रज्ञयोः यथा व्याख्यातयोः एवं यथा प्रदर्शितप्रकारेण अन्तरम् इतरेतरवैलक्षण्यविशेषं ज्ञानचक्षुषा शास्त्राचार्यप्रसाद उपदेशजनितम् आत्मप्रत्ययिकं ज्ञानं चक्षुः तेन ज्ञानचक्षुषा। भूतप्रकृतिमोक्षञ्च भूतानां प्रकृतिः अविद्यालक्षणा अव्यक्त्याख्या, तस्याः भूतप्रकृतेः मोक्षणम् अभावगमनं च ये विदुः विजानन्ति यान्ति गच्छन्ति ते परं परमात्मतत्त्वं ब्रह्म न पुनः देहम् आददते इति अर्थः। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीमद्भगवद्गीताभाष्ये त्रयोदशोऽध्यायः।